इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। केन्द्रीय गृहमन्त्री अमित शाहः अद्य उक्तवान् यत् हुर्रियत संघटनेन सह सम्बद्धौ द्वौ अन्यौ समूहौ पृथक्तावादं परित्यक्तौ। प्रशासनं राइड हेलिंग सेवा सहाकार टैक्सी इति भाटकयानं प्रचालयिष्यति। केन्द्रीय मन्त्री अश्विनी वैष्णवः अवदत् यत् भारतं विश्वस्य द्वितीयं बृहत्तमं 5G इति आपणं संजातम्। भारतं वैश्विक चायोद्यमे महत्वपूर्णं कीर्तिमानं सोपानं प्राप्नोत्। श्रीलंकामतिक्रम्य 24,200 तमे वर्षे विश्वस्य द्वितीयं बृहत्तमं चायनिर्यातकं जातम्। अपि च अस्य वर्षस्य खेलो इंडिया पैरा गेम्स इति प्रतिस्पर्धा अद्य सायंकाले नवदिल्ल्यां भव्य समापन समारोहेण समाप्यते। अथ वार्ताः विस्तरेण। केन्द्रीय गृहमन्त्री अमित शाहः अद्य उक्तवान् यत् हुर्रियत संघटनेन सह सम्बद्धौ द्वौ अन्यौ समूहौ पृथक्तावादं परित्यक्तौ। सः अवदत् यत् जम्मूकश्मीरस्य पृथक्तावादी समूहौ तहरीके इस्तेकलालः तहरीके इस्तिकामतः च प्रधानमन्त्रिणा नरेन्द्रमोदिना निर्मित नूतन भारतं प्रति विश्वासं प्रकटितवन्तौ। गृहमन्त्री सामाजिक सञ्चारपटले एतद् घोषणां कृतवान् यत् पृथक्तावादः अन्तिमावस्थायाम् अस्ति। एकतायाः विजयः च सम्पूर्णे कश्मीरे प्रतिध्वन्यते इति। केन्द्रीय गृह सहकारिता मन्त्री अमित शाह अघोषयत् यत् प्रशासनं उबर ओला इत्युभयोः अनन्तरं सहकारी संस्थाभिः सञ्चालिता राइड हेलिंग सेवा सहकार टैक्सी इति भाटकयानं प्रचालयिष्यति। लोकसभायां चर्चासमये श्री शाहः उक्तवान् यत् एषः उपक्रमः सहकारेण समृद्धिः इत्यस्य अनुरूपम् अस्ति। अपि च कतिपयेषु मासेषु बृहद् सहकारी टैक्सी इति सेवायाः आरम्भः भविष्यति, यस्मिन् द्विचक्रिका वाहनानां भाटकयानानां त्रिचक्रिकानां चतुर्चक्रिका वाहनानां च पञ्जीकरणं सम्भवं भविष्यति तथा च लाभः साक्षात् चालकाय भविष्यति इति। 3.5 साल में सहकारिता मंत्रालय ने दिन रात एक करे और कुछ ही महीनों ओला उबर जैसी एक बहुत बड़ी कोऑपरेटिव सहकार टैक्सी आने वाली है, जो 2 व्हीलर की टैक्सी का भी रजिस्ट्रेशन करेगी, जो रिक्शा का भी रजिस्ट्रेशन करेगी और 4 व्हीलर का भी करेगी, और उसका मुनाफा वो ड्राइवर के पास जाएगा। श्री शाहः अवदत् यत् सहकार से समृद्धि इति न केवलं घोषवाक्यम् अस्ति, अपि च सहकारिता मन्त्रालयस्य गत सार्ध-3 वर्षेषु तत् साधयितुम् अहर्निशं श्रमम् अकरोत् इति। केन्द्रीय मन्त्री अश्विनी वैष्णवः अवदत् यत् अद्य भारतं विश्वस्य द्वितीयं बृहत्तमं 5G इति विपणि सञ्जातम्। अद्य नवदिल्ल्याम् एकं कार्यक्रमं सम्बोधयन् श्री वैष्णवः अवदत् यत् विभिन्नेषु क्षेत्रेषु प्रायः 11 लाख कोटि रूप्यकाणां निवेशः जातः। श्री वैष्णवः उक्तवान् यत् गत 10 वर्षेषु देशे चिकित्सकीय महाविद्यालयानां भारतीय प्रौद्योगिकी संस्थानानां च संख्या द्विगुणिता जाता। सः अवदत् यत् सम्पूर्ण दक्षिणीय समृद्ध देशाः भारतस्य UPI इति देय व्यवस्थां स्वीकर्तुं रुचिं प्रदर्शयन्ति। भारतं वैश्विक चायोद्यमे महत्वपूर्णं कीर्तिमानं सोपानं प्राप्नोत्। श्रीलंकाम् अतिक्रम्य 24,200 तमे वर्षे विश्वस्य द्वितीयं बृहत्तमं चायनिर्यातकं जातम्। टी बोर्ड ऑफ इंडिया इत्यनेन संकलितस्य दत्तांशस्यानुसारं देशे गतवर्षे प्रभावपूर्णं 55,210 लक्षं किलोग्राममित चायस्य निर्यातः अभवत्, येन तस्य निर्याताङ्केषु पर्याप्तवृद्धिः अभवत्। केन्यादेशः शीर्षस्थानं धारयति। भारतस्य चायनिर्यातः गत 10 वर्षेषु औन्नत्यम् अवाप्नोत्, यत् भूराजनैतिक चिन्तायाः कारणेन वैश्विक विपणि अनिश्चितेषु सत्सु अपि महत्वपूर्णं साफल्यम् अवाप्नोत्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राज्यसभायाः सभापतिः जगदीप धनखड़ः केन्द्रीय गृहमन्त्रिणः अमितशाहस्य विरुद्धं कांग्रेस दलस्य विशेषाधिकार प्रस्तावं निराकृतवान्। श्रीशाहस्य वक्तव्यम् आलक्ष्य कांग्रेस दलस्य सांसदः जयराम रमेशः सदने प्रस्तावोऽयम् उपस्थापितवान्। श्रीशाहः स्वकीये वक्तव्ये अवदत् यत् यदा कांग्रेस दलं शासने आसीत् तदा प्रधानमन्त्री राष्ट्रियापत्साहाय्य कोषस्य नियन्त्रणम् एकेन परिवारेण कृतमासीत्। प्रस्तावं निराकृत्य सभापतिः अवदत् यत् सः तं प्रस्तावं समवधानतया पठितवान् यत्र विशेषाधिकारः भङ्गः नासीत् इति। असौ अवदत् यत् सदनं जनानां प्रतिष्ठां विनाशयितुं मञ्चं न भविष्यति इति। सभापतिः सदन सदस्यानाम् आचरणार्थं नूतनाः दिङ्निर्देशाः निर्मातुम् आचारसमित्यै आदिष्टवान्। प्रायः 97 यावत् भारतीय मत्स्यजीविनः श्रीलङ्कादेशस्य निग्रहे सन्ति। 63 यावत् मत्स्यजीविनः दण्डं यापयन्ति। 3 कार्याचरणस्य प्रतीक्षां कुर्वन्ति। अन्ये 11 जनाः निगडिताः च। श्रीलङ्कादेशे कारावासे निवसन्तः भारतीय मत्स्यजीविनां विषये प्रश्नकालावधौ अद्य राज्यसभायां पूरक प्रश्नानाम् उत्तरं ददन् विदेशमन्त्रिणा डॉ जयशंकरेण एतदुक्तम्। सः अवदत् यत् तस्य प्रशासनेन एषा समस्या उत्तराधिकारे प्राप्ता आसीत्। तथा च एतत् प्रकरणं 74-ऊनविंशतितमे वर्षे आरब्धम्, यदा तत्कालीन केन्द्र प्रशासनेन राज्य प्रशासनेन सह परामर्शं कृत्वा अन्ताराष्ट्रिय सागरीय सीमारेखा स्थापिता। सः अवदत् यत् 76-ऊनविंशतितमे वर्षे यत्र मत्स्यपालनक्षेत्रं परिभाषितम् आसीत् तत्र पत्रविनिमयः अभवत्। सः अवदत् यत् 74-75-76-ऊनविंशतितमे वर्षे गृहीतः निर्णयः एव प्रशासनस्य सम्मुखीभूतायाः परिस्थितेः मूलकारणानि सन्ति। डॉ जयशंकरः अवदत् यत् प्रधानमन्त्री मत्स्य सम्पदा योजनायाः अन्तर्गतम् अनवधानेन पारगमनं न्यूनीकर्तुं नौका ट्रांसपोंडर इति यन्त्राणि नियोजयितुं प्रशासनं प्रयतते। जम्मूकश्मीरे एशिया महाद्वीपस्य दीर्घतमायाः जोजिला सुरंगायाः प्रायः 70% कार्यं पूर्णम् अभवत्। श्रीनगर लद्दाखयोः मध्ये प्रत्येकस्मिन् ऋतौ सम्पर्कं प्रदातुम् एतस्याः परियोजनायाः निर्माणार्थं 500-500 कोटि रूप्यकाधिक व्ययः जातः। जोजिला सुरंगा परियोजनायां 13 किलोमीटर मिताधिकस्य सुरंगमार्गस्य निर्माणं सुरंगमार्गं यावत् 17 किलोमीटर मिताधिकानां प्रवेशमार्गाणां निर्माणं च सम्मिलितम्, यस्य दीर्घता आहत्य 30 किलोमीटर मिताधिकम् अस्ति। करीब 2 लाख करोड़ के काम हम जम्मू कश्मीर में कर रहे हैं। 105 टनल बना रही है। एशिया की सबसे बड़ी जोजिला टनल जो 12,000 करोड़ रुपए जिसकी एस्टिमेटेड कॉस्ट थी वो केवल 5,500 करोड़ में बनाकर 5वीं बार टेंडर हुआ, पैसे बचाकर उसका काम 70% पूरा हुआ है। ये कारगिल के पहाड़ी के नीचे है। -8 डिग्री तक टेम्परेचर है और उस कठिनाई में हमारे लोगों ने बहुत अच्छा काम किया है। 25-2000-तमवर्षस्य खेलो इंडिया पैरा गेम्स इति प्रतिस्पर्धा अद्य सायंकाले भव्य समापन समारोहेण समाप्तं भविष्यति। भारत क्रीडा प्राधिकरणेन आयोजितेऽस्मिन् समारोहे युव कार्याणां तथा क्रीडा राज्यमन्त्री रक्षा निखिल खड़से भागं भजिष्यति। स्पर्धायाः अन्तिमे दिने पैरा टेबल टेनिस इत्यस्याः क्रीडायाः निर्णायकद्वन्द्वे क्रीडकाः उत्तमं प्रदर्शनं कृतवन्तः। पुरुषवर्गस्य 6ठं वर्गे येजदी अस्पी भामगरा स्वर्णपदकं, विकास ठाकुरः रजतपदकं च विजितवान्। महिलानां 6ठ वर्गस्य स्पर्धायां भाविका कुकड़िया स्वर्णपदकं, जमानी नूरजहां नुराली रजतपदकं च प्राप्तवती इति वार्ताः।